सरवणभवा देवसेन षट्कं करतलराजच्छक्ते स्वरदपराभूतकुन्दसुमगर्वा सुरवरनिषेविताङ्ग्रे शरवणभव पाहि देवसेने सा तटिदाभदेहकान्ते कटिविलसत्पीतवर्णकौ पठितसुरासुरभो शरवण भव पाहि देवसेनेशालग्रीवतनुद्भव बालदिनेश न कोटिनिभदेहा कालप्रतिभटमोदश्रवण भव पाहि देवसेनेशा पदजितपङ्कज पङ्कज भव पङ्कजनेत्रमुख्यसुरव्या पदवीं प्रापय महतीं शरवन भव पाहि देवसेने सा तारकदैत्यनिवारकतारापतिगर्वहारिषड्वक्त्रा तारक भवाम्बुरासे शरवण भव पाहि देवसेनेश पर्वतसुतामनोऽम्बुजसद्य सञ्जातवासरे सता विभो शरवण भव पाहि ीतिशृङ्गेरिजगद्गुरुश्रीसच्चिदानन्दा शिवाभिनवन् नृसिंहभारती स्वामिभिः विरचितं श्रीशरवणभवदेवसेने स षट्कं सम्पूर्णम्